वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां कृते स्वागतं व्याहरामि। तत्र पाठ्यविषयः भवति लघुशब्देन्दुशेखरस्य कारकप्रकरणम्। इतः पूर्वं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रविषये चर्चा सञ्जाता। अधुना तु संबोधने च कारके इति सूत्रद्वयम् अधिकृत्य विचारः भविष्यति। अत्र मुख्याः अंशाः पाठ्यांशस्य भवन्ति। संबोधने च इति सूत्रे चत्वारः मुख्याः अंशाः सन्ति। संबोधने च सूत्रस्य अर्थः, संबोधनपदार्थः, संबोधनस्य फलम्, अनुवाद्ये संबोधनविभक्तिः। एवं च कारके इति सूत्रविषये त्रयः मुख्याः अंशाः सन्ति। यथा कारके इति सूत्रार्थः कारकसंज्ञा, कारकस्वरूप इति। आदौ संबोधने च इति सूत्रे पदद्वयम् अस्ति। संबोधने इति सप्तम्यन्तं पदं, च इति अव्ययं पदम्। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रात् प्रथमा इति पदम् अत्र अनुवर्तते। तेन संबोधने प्रथमा स्यात् इति सूत्रार्थः सम्पन्नः। सूत्रं षड्विधं भवति: संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारश्च। तेषु षड्विधेषु सूत्रेषु संबोधने च इति विधिसूत्रं भवति। ज्ञानप्रातिपदिकात् इति सूत्रात् प्रातिपदिकात् इति अधिकारतः लब्धम्। प्रातिपदिकार्थमात्रे वर्तमानात् संबोधनवाचिनी प्रथमा इति सूत्रार्थः संगच्छते। अस्य सूत्रस्य किं प्रयोजनम् इति मनसि जिज्ञासा उदेति। यतोहि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण संबोधनेपि प्रथमा स्यात्। हे राम इत्यत्र प्रातिपदिकार्थत्वम् अस्ति। अतएव अनेन सूत्रेण प्रथमा स्यात्। किमर्थं संबोधने च इति सूत्रं पाणिनिना प्रणीतम् इति जिज्ञासा उदेति। वस्तुतः अत्र प्रातिपदिकार्थसूत्रे पाणिनिना मात्रग्रहणं कृतम्। अतएव प्रातिपदिकात् यत् किमपि आधिक्यम् अस्ति तर्हि तत्र प्रथमा न सिद्ध्यति। हे राम, हे देवदत्त इत्यादौ संबोधनाधिक्यम् अस्ति। अतः संबोधनाधिक्ये प्रातिपदिकार्थसूत्रेण प्रथमा न प्राप्नोति। एतदर्थं संबोधनाधिक्येपि प्रथमा विधानाय पाणिनिना संबोधने च इति सूत्रं प्रणीतम्। तत्र संबोधने च इति सूत्रेण यदि प्रथमा विधीयते तर्हि संबोधनपदस्य कः अर्थः इति प्रश्नः समागच्छति। अत्र संपूर्वकात् बुधधातुः भावे अर्थे ल्युट् प्रत्ययो भवति। तेन संबोधनपदं निष्पद्यते। यतोहि लुट् प्रत्ययस्य अनादेशः भवति। बुधधातोः पूर्णध्यानाकर्षणानुकूला क्रिया इति अर्थः। अभिमुखीकृत्य ध्यानाकर्षणं कृत्वा ज्ञापनं संबोधनम् अथवा बोधनाय समुखीकरणं संबोधनम् अथवा अभिमुखीकरणं संबोधनम्। प्रयक्तृ वचनार्थग्रहणे सादरत्वभवनं
भवति संबोधनस्य अर्थः। संबोधनस्य व्यंजकं मुखपरावृत्त्यादि। संबोधन विभक्त्यर्थः कः इति विचार प्रसंगे प्राच्यनव्ययोः मध्ये मतभेदो दरीदृश्यते। नव्यानां मते प्रकृतवाक्यार्थबोधाश्रयत्व प्रकारक इच्छा उद्देश्याभिन्नः रामादिः संबोधन विभक्त्यर्थ। रामादेः प्रवर्तना संबंधेन क्रियायाम् अन्वयः। प्राचां मते तु संबोधन विभक्तेः उद्देश्यतायाम् इच्छायां प्रकृतवाक्यार्थ विषयक बोधे च खण्डशः शक्तिः। संबोधनस्य उद्देश्यतायाम् अन्वयः, उद्देश्यतायाः इच्छायाम् अन्वयः, इच्छायाः प्रयुक्तवाक्यार्थबोधे अन्वयः, तस्य च क्रियायाम् अन्वयः इति प्राचां मतं भवति। संबोधनं प्रकृत्यर्थं प्रति विशेष्यं, क्रियां प्रति विशेषणं भवति। तदुक्तं भर्तृहरिणा संबोधनपदं यच्च क्रियायां विशेषणं व्रजानि देवदत्त तथा निघातो न शक्ति। संबोधनपदं क्रियायां विशेषणं भवति। एतदर्थे किं प्रमाणम् इति जिज्ञासायां भर्तृहरिवचनम् अत्र प्रमाणत्वेन प्रस्तौति। संबोधनपदं यच्च तत्क्रियायां विशेषणं व्रजानि देवदत्तेति निघातो अत्र तथाशते। अत्र कारिकया एतत् प्रमाणीक्रियते यत् संबोधनपदं क्रियायां विशेषणं भवति। आख्यातं सविशेषणं वाक्यम् इति वाक्यलक्षणं वैयाकरणैः स्वीकृतम्। एवञ्च समर्थः पदविधि इति सूत्रस्य व्याख्यानावसरे वार्तिककारेण कात्यायनेन वाक्यस्य बहूनि लक्षणानि प्रदर्शितानि। एकतिं वाक्यम् इति वाक्यलक्षणस्य व्याख्यानप्रसंगे आख्यातं सविशेषणं वाक्यम् इति कात्यायनेन प्रतिपादितं। तच्च अन्यैः वैयाकरणैः अङ्गीकृतं। तत्र संबोधनस्य क्रियाविशेषणत्वं नास्ति। अतएव क्रियाविशेषणत्व अभावात् तस्य वाक्यात्वं वाक्यत्वम् अपि न संपद्येत। एवञ्च समानवाक्ये विधीयमानः अनुदात्तः हे देवदत्त व्रजानि अहम् इत्यत्र निघातः न प्राप्नोति। यदा समानवाक्यं भवति तदैव हे देवदत्त व्रजानि अहम् इत्यत्र निघातस्वरः प्राप्नोति। अत्र यदि एकवाक्यत्वं नास्ति तर्हि कथं निघातस्वरः स्यात् इति जिज्ञासायाम् उच्यते। संबोधनं क्रियां प्रति विशेषणम्, अतएव तत्र निघातस्वरः सिद्ध्यति एव। तर्हि संबोधनस्य किं फलम् एतद्विषये अधुना विचारः क्रियते। भट्टोजिदीक्षितस्य मते किमपि फलं नास्ति, किन्तु नागेशभट्टस्य मते संबोधनस्य फलद्वयम् अस्ति, प्रवृत्तिः निवृत्तिश्च। प्रवृत्तेः उदाहरणं भवति हे राम घटमानय। अत्र घट आनयन कर्मणि रामस्य प्रवृत्तिः भवति। हे राम घटमानय इति वाक्ये आनय भवति क्रियापदं, घटं भवति कर्मपदं। रामम् उद्दिश्य तत्र घटम् आनय इति उच्यते। अतएव घट आनयन कर्मणि रामस्य प्रवृत्तिः भवति। एतत्तु प्रवृत्तेः उदाहरणम्। निवृत्तेः उदाहरणं भवति हे राम अग्रे व्याघ्रो अस्ति।
अत्र निवर्तस्व इति क्रियायाः अध्याहारः कर्तव्यः। अग्रे व्याघ्रो अस्ति इति निशम्य राम अग्रे न गत्वा निवर्तते। यतो हि उद्देश्याधिकरणकं गमनम् अनिष्टसाधनम् इति बोधः भवति। यदि अग्रे व्याघ्र अस्ति तत्र गमनं नोचितम् एवं च तत्र अनिष्टसाधनं भवति इति मत्वा रामः गमनात् निवर्तते। अतएव निवृत्तेः उदाहरणं भवति हे राम अग्रे व्याघ्रो अस्ति। प्राचीनमते अर्थात भट्टोजी दीक्षितस्य मतेपि प्रवृत्ति निवृत्त्योः अभावेपि संबोधनं भवति इति सिद्धान्तः। संबोधन विभक्तिः कुत्र भवति इति प्रश्नः समागच्छति। विषयेऽस्मिन् नागेशः ब्रवीति यत् अनुवाद्ये संबोधन विभक्ति भवति। अनुवाद्ये एव संबोधन विभक्तिः आदौ संबोध्यस्य सिद्धि आवश्यकी, तदनन्तरं संबोधन विभक्तेः प्रयोगः करणीयः। स्वबोध्यस्य उद्देश्यत्वे बीजं नागेशेन प्रदर्शितम्। उद्देश्यस्य संबोधनान्तर्थतया तस्य विधेयभूतायां क्रियायाम् अन्वयो भवति। संबोधनपदस्य कारकवाचित्वव्यवहारोऽपि एतन्मूलकः भवति। पूर्वतः सिद्धव्यक्तिबोधकप्रातिपदिकात् संबोधने प्रथमा विधीयते। अर्थात हे राम घटमानय इति वाक्यश्रवणेन तत्र आदौ संबोध्यस्य रूपेण संबोध्यस्य सिद्धि भवति। राम इति संबोधनान्तं पदम्। अत्र सिद्धव्यक्तिबोधक प्रातिपदिकात् राम इति प्रातिपदिकात् संबोधने प्रथमा विधीयते। अतः हे राजन् युधस्व इत्यत्र प्रथमा न सिद्ध्यति। किमर्थम्? अत्र संबोधनान्तं पदं भवति राजन्, तत्र संबोध्यस्य सिद्धिः न जाता। परन्तु राजा भव युधस्व इति वाक्ये संबोधने प्रथमा न भवति। यतो हि अस्मिन् वाक्ये राजा भवति विधेयः न तु उद्देश्यः। यदा कश्चन युवराजः वर्तते, राजा नैव सञ्जातः, तत्र उद्दिश्य कश्चन कथयति आदौ राजा भव, राज्य आरोहण अनन्तरं राजन् युधस्य इति अनयोः व्यवस्थया एव प्रयोगः सम्भवति। अत्रार्थे किं प्रमाणम् इति जिज्ञासायां भर्तृहरिणा वाक्यपदीये उक्तं यत् सिद्धस्य अभिमुखी भावमात्रं संबोधनविधुः प्राप्ताभिमुख्यो हि अर्थात्मा क्रियासु विनियुज्यते। अतएव आदौ संबोध्यस्य सिद्धिं विना संबोधन विभक्तेः प्रयोगः भवितुं नार्हति इति नागेशस्य सिद्धान्तः। संबोधन विभक्तेः किम् उदाहरणम् इत्यस्मिन् विषये चर्चा क्रियते। हे राम मां पाहि इति उदाहरणम्। अत्र संबोधनार्थसूचिका प्रथमा सुविभक्तिः वर्तते। हे राम इत्यत्र राम इति संबोधनान्तं पदं, तत्र संबोधनार्थसूचनाय प्रथमा विभक्तेः
अर्थात सुविभक्ते प्रयोगः कृतः। यस्य एकत्वं ध्यानाकर्षणं च अर्थः। तत्र प्रथमा विभक्तौ एकवचने सुविभक्तिः विधीयते। सुविभक्तेः अर्थः भवति एकत्वं, संबोधनस्य अर्थः भवति ध्यानाकर्षणम्। अतएव हे राम इति उक्ते यस्य एकत्वं ध्यानाकर्षणं च अर्थः। हे राम इति संबोधनं, तस्य संबोधनस्य प्रयोजनं भवति ध्यानाकर्षणं। तस्य विषयः मम रक्षणं। यद्यपि हे शब्दं विनापि संबोधस्य प्रतीतिर्भवति। यथा राम मां पाहि, अस्मिन् वाक्ये हे इत्यस्य प्रयोगः नास्ति, तथापि संबोधनस्य प्रतीतिर्भवति। तथापि स्पष्टार्थं हे, अपि, भो इत्यादयः शब्दाः अस्माभिः प्रयुक्ताः। रामायणे वाल्मीकिये एकः श्लोकः विद्यते। भरतम् उद्दिश्य रामः प्राह, त्वं राजा भव भरत, स्वयं नराणां वन्यान् अहमपि राजर्यान् मृगाणां, गच्छ त्वं पुरवरमद्य संपृष्टं संहृष्टत्वम् अहमपि दण्डकान् प्रवक्ष्ये। अत्र त्वं राजा भव इत्यत्र कथं संबोधन विभक्तेः प्रयोगः भवति इति प्रश्नः आगच्छति। वस्तुतः अत्र पद्ये त्वं राजा भव इति संबोधन विभक्त्यन्त भिन्नम् इदं वाक्यम्। पुनरपि प्रश्नः आगच्छति, इन्द्रशत्रोर्वर्धस्व इति भागवते प्रयुज्यमानम् इदं वाक्यं कथं साधु भवति? अत्र कथं संबोधन विभक्तेः प्रयोगः भवति? इन्द्रशत्रो अर्धस्व इति वाक्ये शत्रु इति संबोधनान्तं पदम्। अत्र कथं संबोधन विभक्तेः प्रयोगः भवति इति जिज्ञासायां तत्र समाधत्ते यत् संबोधनम् अत्र आर्षम्। आर्षप्रयोगत्वात् अत्र संबोधन विभक्तेः साधुत्वं विधीयते, अन्यथा अत्र संबोधनं न स्यात्। राम मां पाहि इत्यादौ वा अस्मात् वाक्यात् कीदृशः शब्दबोधः भवति इति जिज्ञासायां नागेशः ब्रवीति यत् अभिमुखी भवत् रामादि उद्देश्यकं प्रवर्तना विषयः रक्षणम् इति बोधः भवति। हे राम इत्यत्र यत् संबोधनं वर्तते तस्य अर्थः भवति अभिमुखी भवत्। तत्र संबोधनं भवति उद्देश्यं, संबोधनान्तं पदं राम, अतएव रामादि उद्देशकम्। पाहि इत्यत्र लोट्लकारे प्रयोगः, तस्य अर्थः भवति प्रवर्तना, अतएव प्रवर्तना विषयः रक्षणम्। एवं प्रकारेण अभिमुखी भवत् रामादि उद्देशकं प्रवर्तना विषयः रक्षणम् इति वाक्यस्य बोधः भवति। दीक्षितस्य मते तु रामनिष्ठ उद्देश्यता निरूपिता या इच्छा तादृश इच्छा विषयीभूतं मत्कर्मकं रक्षणम् इति बोधः भवति। तत्र यदि संबोधन विभक्तेः फलद्वयम् अस्ति, प्रवृत्तिः निवृत्तिश्च, तर्हि यत्र प्रवृत्तिरूपं फलं वर्तते तत्रैव संबोधन विभक्तेः प्रयोगः, यत्र निवृत्तिरूपं प्रयोजनमस्ति तत्रैव संबोधन विभक्तेः प्रयोगः स्यात्। परन्तु व्रजानि देवदत्त इति वाक्ये विधेयभूता क्रिया नास्ति, संबोधन फलभूत प्रवृत्ति निवृत्त्योः अपि अभावः विद्यते। अतएव
संबोधनस्य अभावात् तत्प्रयोज्या प्रथमा विभक्तिः कथं सिद्ध्यति नागेशमते इति प्रश्नः समुदेति। वस्तुतः व्रजानि देवदत्त इति वाक्ये जानीहि इति क्रियाः अध्याहारः कर्तव्यः। व्रजानि हे देवदत्त त्वं जानीहि इति वाक्यस्वरूपम्। अहं व्रजानि हे देवदत्त त्वं जानीहि। त्वत्कर्तृकः ज्ञानानुकूलव्यापारः इति अस्य वाक्यस्य अर्थः सम्पन्नः। इत्थमत्र प्रवृत्तिरूपं फलं वर्तते, एवञ्च विधेयभूता क्रियापि वर्तते। व्रजानि इत्यादौ तु व्रजनस्य ज्ञाने ज्ञाने च उद्देश्यतया देवदत्तस्य अन्वयः सम्भवति। एवञ्च देवदत्तस्य व्रजने परम्परया अन्वयः इति नवीनाः वदन्ति। अतएव प्रवृत्तिरूपस्य फलस्य सत्वात् अत्र संबोधनविभक्तेः साधुत्वम् अस्ति। एवञ्च विधेयभूतापि क्रिया वर्तते। किन्तु प्रश्नः आगच्छति, यत् एकतिङ्वाक्यम् इति वाक्यलक्षणं महाभाष्ये प्रदत्तं। यदि व्रजानि हे देवदत्त त्वं जानीहि इति वाक्यस्वरूपं स्यात् तर्हि अत्र एकवाक्यता नास्ति, वाक्यद्वयं सम्पन्नं। व्रजानि देवदत्त इति वाक्ये यदि जानीहि इति क्रियापदस्य अध्याहारः करिष्यते तर्हि व्रजानि अहम् इति एकं वाक्यं, हे देवदत्त त्वं जानीहि इति अपरं वाक्यम्। इत्थं वाक्यद्वयं सञ्जातम्। एवञ्च समानवाक्यत्व अभावात् निघातस्वरः न प्राप्नोति इति शङ्का उदेति। अस्याः शङ्कायाः समाधानार्थं नागेशः यतते। तैः समाहितं यत् वस्तुतः ज्ञाने व्रजनस्य कर्मत्वात् देवदत्तस्य उद्देश्यत्वात् उभयोः समानवाक्यस्थत्वम् अस्त्येव। ज्ञाने व्रजनस्य कर्मत्वं देवदत्तस्य उद्देश्यत्वम् अस्ति। एवञ्च उद्देश्य विधेयभावः वाक्यार्थः इति नियमो वर्तते। अर्थात् व्रजानि विशेषणीभूता क्रिया भवति, एवञ्च जानीहि विशेष्यभूता क्रिया। एकतिङ्वाक्यम् इति वार्तिककृता वाक्यलक्षणं प्रोक्तं, परन्तु अत्र वाक्ये व्रजानि जानीहि इति क्रियापदद्वयम् अस्ति। कथम् अत्र वाक्यलक्षणं संगच्छते अथवा घटते इति जिज्ञासायाम् उक्तं श्रूयमाण एकतिङ्वाक्यम् इति। अत्र वाक्ये व्रजानि इति एकं तिङन्तपदं श्रूयते। देवदत्त व्रजानि इति वाक्ये व्रजानि इति एकमेव तिङन्तपदं श्रूयते, तत्तु व्रजानि इति। किन्तु जानीहि इति तिङन्तपदस्य श्रवणं नास्ति, केवलं तस्य अध्याहारः अस्माभिः क्रियेत। अतः एकवाक्यता उपपद्यते। अथवा अपरम् अपि समाधानं नागेशेन प्रदत्तम्, एकतिङ् विशेष्यकं वाक्यम् इति अर्थः करणीयः। अत्र हे देवदत्त व्रजानि इति वाक्ये व्रजानि इत्यस्य प्राधान्यं नास्ति, जानीहि इत्यस्य प्राधान्यम् अस्ति। अतएव जानीहि इति क्रियायाः प्राधान्यात् एकतिङ् विशेषकं वाक्यम् इति वाक्यलक्षणं सम्पन्नं। भूषण सारेपि पश्य मृगो धावति
इति वाक्यस्य एकवाक्यत्वं साधनाय कौण्डभट्टेन समाहितं यत् पश्य मृगो धावति इति वाक्ये पश्य इति क्रियापदं वर्तते, धावति इति क्रियापदं वर्तते, कथं तत्र एकवाक्यता अस्ति इति जिज्ञासायां तैः उक्तम् एकतिं प्रधानीभूतं वाक्यम् इति। अनेन व्रजानि देवदत्त त्वं जानीहि इत्यत्र एकवाक्यता सम्पद्यते। अत्र मत्कर्तृकगमनम् उद्देश्यं त्वत्कर्तृकज्ञानं विधानं भवति। उद्देश्य विधेय भावो वाक्यार्थः। व्रजानि इत्यत्र प्राप्तकाले लोट्लकारः भवति, अतएव न कश्चन दोषः। तत्र धिङ्मूर्ख इति प्रयोगः विद्यते। कथम् अत्र संबोधन विभक्तेः साधुत्वम् अस्ति इति जिज्ञासा उदेति। तत्र नागेशः कथयति विधेयभूतक्रियायाम् अन्वयस्वीकारे यदि गच्छ इति क्रियायाः अध्याहारः करिष्यते, हे मूर्ख धिङ् गच्छ इति वाक्यं सम्पन्नं भवति। अतएव अत्र प्रथमा सिद्ध्यति, परन्तु धिग्जोके द्वितीया विभक्तिः अपि प्राप्नोति। तर्हि अत्र द्वितीया स्यात् अथवा संबोधने प्रथमा स्यात् इति विचारे उपपद विभक्तेः कारक विभक्तिः वलीयसी अनया परिभाषया अत्र प्रथमा स्यात्। यथा प्रथमा विभक्तिः भवति कारक विभक्ति, एतद् विषये पूर्वं मया आलोचितं। तत्र पतञ्जलिना अपि प्रथमा विभक्तेः कारकत्वम् अस्ति इति उक्तम्। अतएव प्रथमा विभक्तेः बलवत्वात् धिङ्मूर्ख इति प्रयोगस्य साधुत्वम् अस्ति। यदा धिग्जोगे द्वितीया विभक्ति भवति, सा तु उपपद विभक्ति भवति, अतएव अत्र द्वितीया नास्ति। यदि गच्छ इति क्रियायाः अध्याहारः अस्माभिः न करिष्यते तर्हि मूर्खं धिक् इति द्वितीया विभक्तेः साधुत्वम् अपि अस्ति। संबोधने च इति सूत्रस्य वाक्यार्थः सम्पन्नः। अधुना कारके इति सूत्रस्य कः अर्थः इत्यस्मिन् विषये विचारः करिष्यते। अत्र त्रयः मुख्याः अंशाः सन्ति। कारके इति सूत्रस्य कः अर्थः, कारक संज्ञा विषय अपि विचारः विहितः, एवं च कारकस्य किं स्वरूपम् एतत् सर्वम् आश्रित्य अधुना चर्चा करिष्यते। कारके इति सूत्रस्य विचार प्रसंगे आदौ सूत्रार्थः, ततः कारक संज्ञा, ततः कारक स्वरूपम्, तत्र अवान्तर क्रिया द्वारा प्रधान क्रिया निष्पादनं कथं भवति, असन्निहितस्य संप्रदानस्य कारकत्वं कथम् अस्ति, कर्मणः अनुत्पत्ति दशायाम् अपि कर्मत्वं कथं सिद्ध्यति, स्तोकं पचति इत्यत्र फलस्यापि कर्मत्वम् अस्ति न वा इत्यादयः विषयाः अधुना आलोच्यन्ते। अधुना कारके इति सूत्रस्य अर्थविषये विचारः करिष्यते। कारके इति सूत्रं वर्तते। प्रश्नः आगच्छति, किं भूतम् इदं सूत्रं? सूत्रं षड्विधं भवति: संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारश्च। एतेषु षड्विधेषु सूत्रेषु कारके इति अधिकार सूत्रम्। कारके इति अधिक्रियते कुत्र न तत्तद् कर्तृकर्म करण संज्ञा विधायकेषु सूत्रेषु कारके इति सूत्रस्य
उपस्थितिः भवति। यतो हि इदम् अधिकारसूत्रम्। अधिकारो नाम योगे योगे उपतिष्ठते अथवा उत्तरोत्तरगमनम् अधिकारः। अनेन कर्तृ संज्ञा विधायक सूत्रे, कर्म संज्ञा विधायक सूत्रे, करण संज्ञा विधायक सूत्रे च अस्य कारके इति सूत्रस्य उपस्थितिः भवति। एवं च तत्र विधिसूत्रेण साकम् एकवाक्यतया अस्य सूत्रस्य उपयोगः भवति। तत्प्रयोजकहेतुश्च इति सूत्रणं यावत् अस्य सूत्रस्य अधिकारो वर्तते। कारके इति पाणिनीयव्याकरणे एका संज्ञापि भवति। संज्ञात्वेन रूपेण अस्य व्यवहारः विधिशास्त्रेषु वर्तते। अधुना कारके इति सूत्रस्य कः अर्थः इति विचारप्रसंगे नागेशेन उच्यते यत् कारके इति सप्तम्यन्तं पदं वर्तते, किन्तु अत्र प्रथमार्थे सप्तमी विहिता। छन्दोवत् सूत्राणि भवन्ति इति नियमेन व्यत्ययेन तत्र सप्तमी विहिता प्रथमार्थे। एवं च कारकं कर्मसंज्ञं स्यात् इति अर्थः आगच्छति। कारके इति प्रथमार्थ सप्तम्याः कुत्र अन्वयः भवति इति जिज्ञासायाम् उच्यते। गम्यमानोऽपि क्रिया कारक विभक्तौ प्रयोजिका इति नियमेन तत्र भवति इति क्रियायाः अध्याहारः भवति, तया क्रियया साकम् अन्वयो विधीयते। अतएव न कश्चन दोषः। एवं च आदौ सामान्यतः कारकसंज्ञा विधेया, तदनन्तरं विशेषरूपेण कर्तृकर्मादि संज्ञा विधेया। एवं च विशेषसंज्ञया सामान्यसंज्ञायाः बाधो न भवति। कारकाधिकार सामर्थ्यात् तत्र एकस्मिन् समये संज्ञाद्वयस्य विधानं भवत्येव। अतः आदौ कारकसंज्ञा तदनन्तरं कर्मादिसंज्ञाः विधीयन्ते। अतएव कारकं सत् कर्मसंज्ञं स्यात् इति अर्थः सम्पद्यते। अथवा तत्र कारके इति यथा सप्तमी श्रूयते तथैव अस्तु, तत्र व्यत्ययः न कर्तव्यः। जनकम् इति अध्याहारः करणीयः। अत्र या सप्तमी सा तु विषयसप्तमी भवति। अतएव तत्र न कश्चन दोषः भवति। अनेन प्रकारेण तत्र कारके इत्यत्र स्वरितत्व प्रतिज्ञया कारकादि षट्कम् एव गृह्यते। अतएव नटस्य नटश्रवणम् इत्यत्र कृदुतर प्रकृतिस्वरः न सम्पद्यते। नटस्य श्रवणम् इति वाक्ये श्रवणम् इति कृदन्तपदं वर्तते, ततः पूर्वं नटस्य इति षष्ट्यन्तं पदम् अस्ति। षष्ट्यन्तपदस्य कारकत्वं नास्ति, अतएव तत्र कृदुतर प्रकृतिस्वरः न सिद्ध्यति। परन्तु ग्रामे वासे इत्यत्र ग्रामे इति सप्तम्यन्तं पदं वर्तते, तत्तु कारकम् अस्ति। अतएव ग्रामे वासः इत्यत्र थाथादि प्रकृतिस्वरः सिद्ध्यति। तदनन्तरं विचारः आगच्छति, कारक इति एका संज्ञा न वा। एतस्मिन् विषये तत्र पतञ्जलिना महाभाष्ये विचारः प्रदर्शितः। कारके इति एका संज्ञा भवति। कथं यदि संज्ञा भवति तर्हि संज्ञासंज्ञे भावः तत्र निर्देष्टव्यः, किन्तु अत्र संज्ञिनः निर्देशः नास्ति। संज्ञिनः निर्देशभावात् संज्ञासंज्ञे भावः न युज्यते। अतएव कथं संज्ञासूत्रम् इति जिज्ञासायां पतञ्जलिना उक्तं कारके इति महती संज्ञा वर्तते। संज्ञा च नाम जतो न लघ्यः
लघ्वर्थम ही संज्ञाकरणम तत्र महत्याः संज्ञायाः करणे अन्वर्थ संज्ञा यथा विज्ञायते इति अतएव करोति इति कारकम इति व्युत्पत्त्या तत्र महति संज्ञायाः निर्देशः पतंजलिना कृतः एवं च अनेन क्रियाजनकत्वस्य संज्ञिनः लाभो भवति अतएव कारके इति संज्ञा सिद्ध्यति। तदनन्तरं कारकस्य किं स्वरूपम् इत्यस्मिन् विषये यदि विचारः करिष्यते तत्र महान् मतभेदः दृश्यते। नागेशस्य मते क्रियाजनकत्वं कारकत्वम् अस्ति। कथम् इति चेत् तत्र करोति क्रियां निवर्तयति सम्पादयति अथवा कर्तृकर्मादि व्यपदेशान् करोति इति व्युत्पत्त्या क्रियाजनकत्वं कारकत्वम् इति अर्थः समागच्छति। अर्थात् जन्यजनक भाव घटित क्रिया कारकादि संबंध क्रियान्वयी इति अर्थः। एवं च ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इति वाक्ये ब्राह्मणस्य क्रियाजनकत्व अभावात् कारकत्वं न सिद्ध्यति। यतो हि पृच्छति इति क्रियया साकं ब्राह्मणस्य अन्वयः नैव सम्भवति। अतएव ब्राह्मणस्य इति यत् षष्ट्यन्तं पदं वर्तते तत्र क्रियाजनकत्व अभावात् अन्वय नैव भवति अतएव कारकत्वं नास्ति। पुत्रस्य तु कारकत्वम् अस्ति यतो हि क्रियया साकं पुत्रस्य अन्वयः भवति। एवं च कुलालजनकम् इव अत्र ब्राह्मणस्य अन्यथा सिद्धत्वम् अस्ति। अन्यथा सिद्धत्वं नाम यस्य उपस्थिति अभावे अवर्तमानेपि क्रिया निष्पन्ना भवति। अत्र ब्राह्मणस्य अभावेपि पृच्छा क्रिया निष्पन्ना भवति। अतएव क्रियाजनकत्वं कारकत्वम् इति नागेशेन समाहितं किन्तु भट्टोजीदीक्षितस्य मते क्रियान्वयित्वं कारकत्वम् इति उक्तम् अस्ति। एवं च भर्तृहरिणा तत्र साधनं कारकम् इति उक्तम्। एवं च शक्तिः कारकम् इति कयटेन प्रतिपादितं। क्रियाहेतुः कारकं क्रियानिमित्तं कारकम् इत्यादीनि लक्षणानि शास्त्रकारैः बहुधा प्रदर्शितानि सन्ति। तत्र अपरोपि प्रश्नः आगच्छति अवान्तर क्रियाद्वारा प्रधानक्रियायाः निष्पादकत्वम् अस्ति। यथा तण्डुलं पचति इति वाक्ये तत्र व्यापारः पचधातोः अर्थद्वयमस्ति फलं व्यापारश्च। अत्र प्रधानक्रिया भवति विक्लिति अनुकूल व्यापारः भवति प्रधानः। यतो हि विक्लिति अनुकूल व्यापार माध्यमेन तत्र फलस्य साधनं भवति। विक्लिति रूपं फलं भवति। अस्य फलस्य जनकः तत्र क्रिया भवति। एवं च तत्र विक्लितिरूप फलस्य साधने बहवः अवान्तर व्यापाराः सन्ति। तत्र यथा फुत्कारत्वम् अधसंतापनत्वं दर्वीघटनत्वम् एते अवान्तर व्यापाराः सन्ति। एवं च अवान्तर क्रियाद्वारा प्रधानक्रियायाः निष्पत्तिः भवति इति सिद्धान्तितम्। यत्र यत्र कस्यापि क्रियायाः प्राधान्येन विवक्षा भवति तस्य कर्तृत्वं सिद्ध्यति। यथा काष्ठं पचति अत्र काष्ठस्य मुख्यत्वेन विवक्षा भवति अतएव कर्ता। स्थाली पचति अत्र स्थाली इत्यस्य मुख्यत्वेन विवक्षा भवति अतएव स्थाली भवति कर्ता। अन्यथा यदि मुख्यत्वेन प्राधान्येन वा विवक्षा न भवति तर्हि तत्र कर्तृत्वं न सिद्ध्यति। यथा स्थाल्यां पचति इति वाक्ये स्थाली भवति अधिकरणं, काष्ठैः पचन्ति इति वाक्ये काष्ठं भवति करणम्। एवं प्रकारेण नियमः आचार्यैः कृतः।
असन्निहितस्य संप्रदानस्य कारकत्वम् अस्ति न वा इति विचारप्रसंगे नागेशेन समाहितं यत् असन्निहितस्य संप्रदानस्यापि कारकत्वम् अस्ति। यदा संप्रदानः उपस्थितः भवति, सन्निहितः भवति, तदा संप्रदानसंज्ञा भवति। यथा विप्राय गां ददाति इति वाक्ये तत्र विप्रः भवति संप्रदानं, सः यदा सन्निहितः भवति अथवा धातुः यद् ज्ञानं भवति तस्य पूर्वकालिकत्वं यदि संप्रदानम् अस्ति तर्हि संप्रदानसंज्ञा सिद्ध्यति। यदि जनिष्यमाणाय पुत्राय गां दास्यामि इति उच्यते, तत्र यत् संप्रदानं भवति पुत्रः स तु अधुना नास्ति, न सन्निहितः, एवं च धातुः ज्ञानपूर्वकालिकत्वं नास्ति, अतः कथं संप्रदानत्वं सिद्ध्यति इति प्रश्नः आगच्छति। तदुपरि नागेशेन उच्यते यत् यद्यपि संप्रदानं सन्निहितं नास्ति तथापि धातुः बुद्धौ वर्तते। दाता यः तस्य बुद्धौ पुत्रस्य परिकल्पना अस्ति, अतएव बुद्धौ संप्रदानस्य विद्यमानत्वात् तत्र संप्रदानसंज्ञा सिद्ध्यति एव, नास्ति कश्चन तत्र दोषः। अस्मिन् विषये द्वितीयं समाधानम् अपि प्रदेयम्। अथवा ज्ञान कथम अथवा संप्रदान ज्ञानवर्तिन्याः ज्ञानजनकतया संप्रदाने आरोपः विधेयः, अतएव आरोपं विधाय अपि जनिष्यमाणाय पुत्राय गां दास्यामि इति वाक्ये संप्रदानस्य सिद्धिर्भवति। अत्र पुनरपि प्रश्नः आगच्छति, यदा घटं निर्माति यः तदानीं घटस्य उत्पत्तिः नैव जाता, घटकार्यं प्रचलति। यदि तत्र प्रश्नः आगच्छति त्वं किं करोषि इति प्रश्ने सः कथयति घटं करोति। अत्र घटस्य अनुत्पत्तिदशायां घटं करोति इति प्रयोगः इष्यते, तदा घटस्य अभावेन क्रियाजनकत्वं नास्ति। एवं क्रियाजनकत्व अभावात् घटम् इत्यत्र कर्मकारकत्वं न स्यात्। एवं अपि घटं स्मरति इति वाक्ये घटम् इत्यस्य अभावात् कथं कर्मकारकत्वस्य प्रयोगः भवति इति शंका जागर्ति। वस्तुतः अत्र घटं करोति इत्यत्र घटे बुद्धिस्थत्वरूप व्यापारो वर्तते, अतः बौद्धघटस्य कल्पना करणीया। बौद्धघटस्य अनुत्पादनीयतया नियतपूर्ववर्तित्वम् अस्ति, तेन घटे ज्ञानजनकत्वं निश्चीयते। बौद्धपदार्थः वैयाकरणैः स्वीकृतः, अतएव बौद्धपदार्थम् अंगीकृत्य समाधानं प्रदत्तं नागेशेन। अथवा घटं करोति इत्यत्र मृदादिजनकत्वस्य, घटं स्मरति इत्यत्र संबंधी ज्ञाननिष्ठजनकत्वस्य घटे आरोपः कर्तव्यः। अतएव तत्र अनुत्पत्तिदशायां घटस्य घटं करोति इत्यत्र कर्मसंज्ञा, घटं स्मरति इत्यत्रापि कर्मसंज्ञा सिद्ध्यति एव। अत्र अपरः विषयः आगच्छति, स्तूकं पचति इति वाक्यम् अस्माभिः व्यवह्रियते। तर्हि स्तूकम् इति क्रियाविशेषणं भवति, एवं च क्रियाविशेषणस्य कर्मत्वम् अस्ति, किन्तु क्रियाविशेषणं भवति फलं, तस्य कथं कर्मत्वम् अस्ति इति प्रश्नः आगच्छति। यतोहि अस्माभिः उच्यते व्यापाराश्रयः कर्ता फलाश्रयः कर्म। यथा तण्डुलं पचति इत्यत्र विक्लितरूपः फलाश्रयः तण्डुलः, अतः तण्डुलस्य कर्मसंज्ञा सिद्ध्यति।
स्तोकं पचति इत्यत्र स्तोकं भवति विक्लितेः विशेषणम्, अर्थात स्तोकं भवति फलं न तु फलाश्रयः, अतः तस्य कर्मसंज्ञा कथं स्यात् इति प्रश्नः समुदेति। वस्तुतः स्तोकं पचति इत्यत्र विक्लितिरूपे फले ज्ञान विषयी भवनम एव व्यापारः, फलस्यापि स्वज्ञानद्वारा व्यापारजनकत्वम्। प्रथमतः फलज्ञानम्, द्वितीयतः फलप्राप्ति इच्छा, ततः फलप्राप्ति उपाय अन्वेषणम्, ततः तादृश उपाये फलसाधनता ज्ञानं, ततः प्रवृत्ति। इत्थं बौद्धक्रमस्य आश्रयणेन स्तोकरूपफलस्य क्रियापूर्ववृत्तिता स्वीकृता, अतएव स्तोकम् इत्यत्र कर्मत्वं सिद्ध्यति। अतएव उच्यते क्रियाविशेषणानां कर्मत्वम् एकत्वं क्लिबत्वं च इति। अधुना यः विचारः अस्माभिः कृतः तस्य सारांशः उपस्थाप्यते। षड्विधेषु सूत्रेषु कारके इति अधिकार सूत्रम, कारके इति प्रथमार्थे सप्तमी, कारके इति महति संज्ञा भवति, महत्याः संज्ञायाः प्रयोजनं भवति अन्वर्थ संज्ञा, अतएव करोति इति कारकम् इति अन्वर्थ संज्ञा भवति। क्रुधातोः णमुल्तृचौ इति सूत्रेण कर्तरि अन्मुल् प्रत्ययः भवति। करोति इति कारकं, करोति क्रियां निवर्तयति, क्रियां संपादयति इति कारकम्, अथवा करोति कर्तृकर्मादि व्यपदेशान् इति कारकम्। क्रियाजनकत्वं कारकम् इति नागेशस्य मतम्, क्रियान्वयित्वं कारकत्वम् इति दीक्षितस्य मतम्, साधनं कारकम् इति भर्तृहरेः मतम्, शक्तिः कारकम् इति कयटस्य मतम्, क्रियानिष्पादकत्वं कारकत्वम् इति परमलघुमञ्जूषायां नागेशेन प्रतिपादितं। हैमव्याकरणे तु क्रियाहेतुः कारकम् इति उक्तम्। काशिकावृत्तौ क्रियानिमित्तं कारकत्वम् इति प्रतिपादितं। कारकशब्दोऽपि योगरूढः, यत् कारकशब्दः यौगिकः भवति एवं च योगरूढोऽपि। अतएव तत्र कारकपदेन षट्कारकाणि गृह्यन्ते। षट्कारकाणि यथा कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणम्। एवं प्रकारेण कारके इति सूत्रस्य व्याख्यानं प्रदत्तम्।